हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 39 श्लोका 6. नृशंसतरकंस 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 ते किमु ते किमु ते किमु मया विनिष्पिष्टया मया विनिष्पिष्टया मया विनिष्पिष्टया नृशंसतरकंस ते किमु मया विनिष्पिष्टया नृशंसतरकंस ते किमु मया विनिष्पिष्टया बभूव भवत् अन्तकः बभूव भवत् अन्तकः बभूव भवदन्तकः बभूव भवदन्तकः बभूव भवदन्तकः क्वचन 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 चिन्तयतां ते हितं चिन्तयतां ते हितं चिन्तयतां ते हितं बभूव भवदन्तकः क्वचन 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 चिन्तयतां ते हितं नृशंसतरकंस ते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितं नृशंसतरकंस ते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितं नृशंसतरकंस ते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वत् अनुजा इति त्वत् अनुजा इति त्वदनुजा इति त्वदनुजा इति त्वदनुजा विभो खलम् उदीर्य तं विभो खलम् उदीर्यतं विभो खलमुदीर्यतं विभो खलमुदीर्यतं विभो खलमुदीर्यतं जग्मुषी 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 इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता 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 भुवि च मन्दिराणि येयुषी भुवि च मन्दिराणि येयुषी भुवि च मन्दिराणि येयुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी
दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी दृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्तकः क्वचन चिन्तयतां ते हितम् इति त्वदनुजा विभो खलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिराण्येयुषी